अथ पितृस्तोत्रम्। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्यो दधावपि नक्षत्राणां ग्रहाणां च वायु अग्न्योर्भसस्तथा द्यावा पृथिवी ओजश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्निशोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्यो दधावपि नक्षत्राणां ग्रहाणां च वायु अग्न्योर्भसस्तथा द्यावा पृथिवी ओजश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान्
पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्रिरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्यो दधावपि नक्षत्राणां ग्रहाणां च वायु अग्न्योर्भसस्तथा द्यावा पृथिवी ओजश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्रिरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्यो दधावपि नक्षत्राणां ग्रहाणां च वायु अग्न्योर्भसस्तथा द्यावा पृथिवी ओजश्च
तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत पितृभ्यो यथा मनसः एतदशेषतः। नमो नमो ये तु नमस्तेस्तु तेजसि ये चैते प्रसीदन्तु स्वधा भुज। सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्यो दधावपि। नक्षत्राणां ग्रहाणां च वायु अग्न्योर्भसस्तथा द्यावा पृथिवी ओजश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम्। अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत एतदशेषतः। ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुज। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां
ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितॄनप्यो दधावपि नक्षत्राणां ग्रहाणां च वायुरग्न्योर्भसस्तथा द्यावा पृथिवी ओजश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्रिरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यथा मनसः नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधा भुज अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान्नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान्नमस्यामहं सर्वान् पितॄनप्यो दधावपि नक्षत्राणां ग्रहाणां च वायुरग्न्योर्भसस्तथा द्यावा पृथिवी ओजश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्रिरूपास्तथैवान्यान्
नमस्यामि पितॄनहम् अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधा भुज। अर्चितानाममूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम् इन्द्रादीनां च नेतारो दक्षमारीचयोस्तथा सप्तर्षीणां तथान्येषां तान् नमस्यामि कामदान् मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्यो दधावपि नक्षत्राणां ग्रहाणां च वायु अग्न्योर्भसस्तथा द्यावा पृथिवी ओजश्च तथा नमस्यामि कृताञ्जलिः देवर्षीणां जनित्रीश्च सर्वलोकनमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः प्रजापतेः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः नमो गणेभ्यः सप्तभ्यस्तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे सोमाधारान् पितृगणान् योगमूर्तिधरास्तथा नमस्यामि तथा सोमं पितरं जगतामहम् अग्निरूपास्तथैवान्यान् नमस्यामि पितॄनहम् अग्रिसोममयं विश्वं यत एतदशेषतः ये तु तेजसि ये चैते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणश्चैव तथा ब्रह्मस्वरूपिणः तेभ्योऽखिलेभ्यो योगिभ्यः पितृभ्यो यता मनसः नमो नमो नमस्तेऽस्तु प्रसीदन्तु स्वधा भुज।